नमो नमः। अधुना प्राणानन्दः बेलूरुतः प्रदत्तस्य विषयोपरि स्वमतम् उपस्थापयितुम् इच्छति। विवेकभ्रष्टानां भवति विनिपातः शतमुखम्। सत्यमेव, यः विवेकशीलः न भवति तस्य विनिपातः समाजे भवति, जीवनं दुःखमयं भवति। अहं सामान्यतया साधारणजीवने घटितमेकमुदाहरणं प्रस्तौमि। एवं दृश्यते, यदा अस्माकं समीपे बहुधनानि सन्ति, वयं यथेच्छं व्ययं कुर्मः, आपदार्थं धनं रक्षेत् सञ्चयेत्, एवं चिन्ता न समायाति। यदा घोरः समयः आपतति, तदैव सम्पूर्णः परिवारः म्रियमाणः भवति, चिन्ता जर्जरिता भवति, सहायतार्थम् अत्र तत्र गन्तुम् एव भवति। अतः सम्यक्तया महापुरुषे कथितमस्ति, आयाभावे व्ययं कुर्वन् कुबेरोऽपि विनश्यति। यस्य यस्य आयस्य अभावः अस्ति, सर्वे परिवाराः न तु समानाः, सर्वेषां परिवाराणां न तु एव समानः आयः, सर्वेषां श्वः आयः एव वर्तते, आयेन एव परिवारः चलति। यथा रावणेन एव मृत्युसमये लक्ष्मणाय राजनीतिशास्त्रं शिक्षयन्नेव कथितम् आसीत् यत् आयाद् बहिः राजकीयव्ययः अधिकं न भवेत्। यः व्ययं भवति प्रशासने, तद् व्ययं न तु एव आयाद् अधिकं भवेत्, तदा एव तेन कथितं। कियान् महान् अर्थनीतिकः आसीत्, अतः सत्यमेव कथितम्, आयाभावे व्ययं कुर्वन् कुबेरपि विनश्यति। यत्र आयः नास्ति, यथेच्छं व्ययं क्रियते, तत्र मनुष्यः विनश्यति, तस्य विनिपातः भवति। आयः यथा भवति, व्ययः तत् न्यूनम् एव भवेत् इति अर्थः। इत्यनेन अस्माकं कल्याणं यदि अधिकं क्रियते तर्हि विनाशं प्रति मनुष्यः गच्छति इति भावः। अयाभावे व्ययं कुर्वन् कुबेरः अपि विनश्यति। एतत् आप्तवचनं बहु समीचीनम् अस्ति, सर्वे एव अनुकरणीयं, स्वजीवने एव मण्डनीयं, समाचरणीयं। नमो नमः।